इयम् आकाशवाणी तिरुवनन्तपुरं केन्द्रं। सम्प्रति संस्कृतपरिपाट्यां कृत्रिमबुद्धिमत्ता इति विषये पत्तनापुरं सेण्ट् स्टीफेन्स् उच्चविद्यालयात् विरमिता संस्कृत अध्यापिका श्रीमती सिनी वीजी भाषते। अद्य अहं कृत्रिमबुद्धिमत्ता इति अत्याधुनिकविषये किञ्चित् वक्तुम् इच्छामि। प्रथमतः वयं ज्ञातुम् अर्हामः किम् एषा कृत्रिमबुद्धिमत्ता। कृत्रिमबुद्धिमत्ता अथवा आर्टिफिशियल् इण्टेलिजेन्स् नाम तादृशी यन्त्रबुद्धिः या मानवानां बुद्धिमिव कार्यं कर्तुं शक्नोति। यदा यन्त्राणि स्वयमेव चिन्तयन्ति, निर्णयं कुर्वन्ति, समस्याः समाधानयन्ति च, तदा तां वयं कृत्रिमबुद्धिः इति वदामः। पूर्वं केवलं मानवाः एव चिन्तयितुं, निर्णयं कर्तुं, शिक्षितुं च समर्थाः आसन्। किन्तु अद्य आधुनिकतन्त्रज्ञानस्य विकासेन यन्त्राणि अपि एतानि सर्वाणि कार्याणि कुर्वन्ति। कृत्रिमबुद्धिमत्तायाः उत्पत्तिः। कृत्रिमबुद्धिमत्तायाः आरम्भः 20तमे शतके अभवत्। प्रसिद्धः वैज्ञानिकः आलन् ट्यूरिङ्ग् इत्यनेन यन्त्रं चिन्तयितुं शक्नोति वा इति प्रश्नः उत्काटितः। तस्य ट्यूरिङ्ग् परीक्षणम् अत्यन्तं प्रसिद्धम् अभवत्। ततः परं बहवः वैज्ञानिकाः एतस्मिन् क्षेत्रे अनुसन्धानं कृतवन्तः। क्रमशः एषां विद्या अत्यन्तं विकसितवती। कृत्रिमबुद्धिमत्ताः मुख्यतः त्रिधा विभज्यते। सङ्कीर्णबुद्धिमत्ताः, नारो एఐ, उदाहरणार्थं भाषानुवादकाः। सामान्यबुद्धिमत्ताः, जनरल् एऐ, एषा मानवत् सर्वेषु कार्येषु निपुणा भविष्यति। अद्यपि एषां पूर्णतया विकसितास्ति न। अतिबुद्धिमत्ताः, सूपर् एऐ, या मानवबुद्धिः अपि अतिक्रान्ता भवति। एषा केवलं कल्पनारूपेण अस्ति। दैनिकजीवने उपयोगः। अद्य कृत्रिमबुद्धिमत्ताः अस्माकं जीवनस्य सर्वेषु क्षेत्रेषु दृश्यते। जङ्गमदूरवाणी अथवा मोबैल् द्वारा वाणीपरिचयः, वाहनचालनस्य स्वयंचालितप्रणाल्या